പ്രിയ പ്രേക്ഷകാः, अत्र ज्योतिषशास्त्रविषये त्रिग्रहयोगफलनिरूपणमेव अहं करोमि। अत्र त्रिग्रहयोगे जाताः ग्रहाः, अन्तर्भूताः ग्रहाः सोमः, चन्द्रः, चन्द्रपुत्रः सौम्यः, कविः शुक्रश्च भवति। तेषां योगे जातः नरः कीदृशः भवति इत्येव अनेन योगेन कल्याणवर्मा स्पष्टीकरोति। प्रथमं भवतः श्लोकमिमं पठन्तु। विद्यासंस्कृतमतिरपि नीचाचारो भवेत् पुमान् जातः, शेर्ष्यो धनप्रलुब्धो बुधभार्गवचन्द्र संयोगे। अत्र चन्द्रबुध शुक्रयोगे जातः नरः कीदृशः पुमान् भवति इति अनेन श्लोकेन आचार्यः स्पष्टीकरोति, विशदीकरोति। सः विद्यासंस्कृतमतिः अपि नीचाचारः भवेत्। विद्यासंस्कृतमतिः, विद्यया संस्कृता मतिः यस्य सः विद्यासंस्कृतमतिः, ईदृशमतिमान् अपि सः कः भवति? नीचाचारः भवति। यद्यपि सः सुविद्वान् सुमतिश्च भवति, तथापि सः नीचाचारेषु प्रवृत्तः तल्परः भवति इत्यर्थः। अस्य अनाचारेषु रतिः भविष्यति इत्येव अस्य वाक्यार्थः। पुनः शेर्ष्यः भवति, सः ईर्ष्यः सः वर्तते, ईर्ष्यः सः वर्तते इति शेर्ष्यः। सः अन्यस्य उल्कर्षे असहिष्णुः भवति, असूयालुः भवति इत्यर्थः। सः धनप्रलुब्धः भवति, सः धने प्रकर्षेण लुब्धः भवति, सः वित्तलुब्धः भवति इत्यर्थः। ईदृश असाधारणयोगः एव चन्द्रबुधशुक्रसंयोगे नरं जनयति। बुधशुक्रयोगे द्विग्रहयोगे अत्यन्तं समीचीनरीत्या एव आचार्येण वर्णितः। वाग्मीभूगणवः सिद्धेन, सः वाग्मी भवति, भूवः भवति, गणवः भवति। अत्र चन्द्रस्य संयोगे त्रिग्रहयोगे श्लोकस्य अस्य फलविषये समीचीनत्वं न अस्ति। धन्यवादः।